कवितां दृष्ट्वा क्रोधसमन्वितः शीर्षे प्रजापरशूलं बाणे सदविसाचिनद ह्रीं ॐ स्वाहा ॐ ह्रीं नरसिंहसमुद्गत्य गजकुम्भाग्रे स्थितः बाहुयुद्धेन युधे तेनो चैस्त्रिदशारिणा ह्रीं ॐ स्वाहा ॐ ह्रीं युध्यमानो ततस्तौतु तस्मान्नागन्मकीन्द्रतो युयुधावे संरब्धो प्रहारैर्वज्रारुणैः ह्रीं ॐ स्वाहा ॐ ह्रीं ततो वेगात्ममुत्पत्य निपत्य सर्गारिणा हरप्रहारेण शिरश्चामरस्य पृथक् कृतम् ह्रीं ॐ स्वाहा ॐ ह्रीं पुरग्रचरणे वीर्याशिया वृक्षाभिदृक्षतः तन्नरुष्टिकरैश्चैव कराळश्च निवापितः ह्रीं ॐ स्वाहा ॐ ह्रीं देवी क्रुद्धा गदापाते चूर्णयामास चोदतं पाषणं भिन्दिकालेन बाणे साम्रं ददान्तरम् ह्रीं ॐ स्वाहा ॐ ह्रीं उग्रास्यमुग्रवीर्यं च तथैव शमहामणम् त्रिनेत्राजत्रिशूलेन जगान परमेश्वरी ह्रीं ॐ स्वाहा ॐ ह्रीं विराटस्यासिनाकाय पादयामास वैशिरः दुर्धरं दुर्मुखं द्रोहो शरीर्निज्ञेयमक्षयम् ह्रीं ॐ स्वाहा ॐ ह्रीं एवं संक्षीयमाणेषु सुसैन्ये महिषासुरः माविषेण स्वरूपेण त्रासयामास ताङ्गणान् ह्रीं ॐ स्वाहा ॐ ह्रीं काञ्चीतुण्डप्रहारेण गुणक्षेमेस्तदापरान् ताम्बूलकाडितां चान्य शृङ्गाभ्यां च विदारितान् ह्रीं ॐ स्वाहा ॐ ह्रीं वेदेन काञ्चिदपरान्नादेन भ्रमणेन च निःश्वासपानेनान्यान् पातयामास भूतले ह्रीं ॐ स्वाहा ॐ ह्रीं विपाक्यप्रमदाद्यैकम् अभ्यतावतसोऽसुरः सिंहं मन्दुं महावीर्य भोवं चक्रे तदम्बिका ह्रीं ॐ स्वाहा ॐ ह्रीं सोऽविकोमा महावीर्य पुरक्षुण्णानीधरः शृङ्गाभ्यां पर्वतानुच्चां शिक्षेपशतनादज ह्रीं ॐ स्वाहा ॐ ह्रीं एकभ्रमणविक्षुण्णामहीतस्य विशीलया दाकुलेन हतश्चाव्यक्लावयामास सर्वदा ह्रीं ॐ स्वाहा ॐ ह्रीं कुलशृङ्गविभिन्नाश्च खण्डं खण्डं ययुद्धनाः श्वासानिदास्ता शतशोधे रुणमसोचराः ह्रीं ॐ स्वाहा ॐ ह्रीं इति क्रोधसमान्मादमापदन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तत्त्वधाय तथा करोत् ह्रीं ॐ स्वाहा ॐ ह्रीं साक्षित्वा तस्य वैकाशं सम्पबन्धमहासुरं तत्याजमाविषं रूपं सोऽपिबद्धो महामृते ह्रीं ॐ स्वाहा ॐ ह्रीं ततसिंहो भवः सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत ह्रीं ॐ स्वाहा ॐ ह्रीं तदेवाशु पुरुषं देवी चिच्चेतसायकैः तं खड्गजर्मणा सार्धं ततः सोऽभून्महागजः ह्रीं ॐ स्वाहा ॐ ह्रीं हरेण च महासिंहं पञ्चकर्षजगर्जन हर्षदस्तु वरं देवी खड्गेन निरकृतदा ह्रीं ॐ स्वाहा ॐ ह्रीं ततो महासुरो भूयो माविषं मौर्यासितः तदैव शोभयामास त्रैलोक्यं सजराधनं ह्रीं ॐ स्वाहा ॐ ह्रीं तदक्रोधा जगन्माता चण्डिका पानमुत्तमम् अहो पुनः पुनश्चैव यथा सारुणलोचना ह्रीं ॐ स्वाहा ॐ ह्रीं अनर्धजासुरसोऽपि बलवीर्यमहोदरः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूतया ह्रीं ॐ स्वाहा ॐ ह्रीं राजसाङ्गेन नूतयन्ति सर्वैः
युवाशतं मतो भूता